बृहत्सामक्षेत्रवृद्धवृष्टियं दृष्टवाजश्वितमुग्रवीरम् इन्द्रस्तोमेन पञ्चदशेन मध्यमिदं वातेन सगरेण रक्षा ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे ज्ञानसरस्वती देवताभ्यो नमो नमः। पद्मवर्णां दामिगोपह्वजे श्रियं चन्द्रां प्रभासां यशसाज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मिनीं शरणमहं प्रपद्ये लक्ष्मीर्मे नश्यतां त्वां वृणे आदित्यवर्णे तपसोऽधि जातो वनस्पतिस्तव वृक्षोदविल्वः तस्य बलानि तपसानि सन्तु मायान्तराजाश्चवाच्या अलक्ष्मीः उपैतुवां देवदगः कीर्तिश्रमणिनाथः प्रादुर्भूतोऽस्मि राष्ट्रेऽस्मिन् कीर्तिवृद्धिं ददातु मे क्षुत्पिबा सत्कृतायास्तु मंगलम जलाध्यक्षं करोमि दिव्यरक्षां धारयामि नमस्करोमि गोविंदा जय बोल अन्नपूर्ण महामाता माता जगमनादेवी भोजनार्दनः बान्धवा विष्णुमुद्राजं स्वदेशो भुवनत्रयम् ब्रह्माजा आयुः कीर्तिं प्रदां ददुः भागते नेमेणं प्रणयते ब्राह्मणाजुषेय वृद्धरेज ब्राह्मणो वै सर्वा देवता विवृद्धरते यावदी वै सर्वा वेदविदि ब्राह्मणे वदन्ति तस्मात् ब्राह्मणेभ्यो वेदविद्योदिवेदिवे नमस्कुर्यात् सर्वं जयति श्रीर्वच्चस्वमायुष्यमारोग्यमावेदाशोपमानं महीयते नान्यं धनं वशं बहुभद्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति यदायु पुरुषस्येन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति आयुरारोग्यैश्वर्यधनधान्याभिवृद्धिरस्तु मनोवाञ्छा फलसिद्धिरस्तु स्वगृहे अखण्डलक्ष्मीस्त्रीवादनुग्रह कृपाकटाक्ष फलसिद्धिरस्तु तदास्तु पुत्रस्य पुत्रिकायाः अखण्डविद्याबलप्राप्तिरस्तु तदास्तु व्यापाराणान्तरतराभिवृद्धिरस्तु तदास्तु सत्याः सन्ति यजमानस्य कामाः रोचनो रोचमानः शोभनः शोभमानः कल्याणः